आप्यायस्व समेदधे विश्वधस्तोमवृष्णियं भवा वाचस्य संहते सद्यो जातं प्रबध्यामि सद्यो जाताय वै नमो नमः भवे भवे नादिभवे भवोऽस्ववान् भवोद्भवाय नमः कपीश्वराय नमः इति क्षीरेण स्नपयामि आप्याय स्वसमेतधे विश्वधस्तोमवृष्णियं भवा वाजस्य संहते कपीश्वराय नमः इति क्षीरेण स्नपयामि क्षीरस्नानान् समर्पयामि दधिक्रावन्नो इति दधिः दधिक्रावन्नो अघारुषं धिष्णोरस्वस्य वाजिनः सुरभिनो मुखाकरत् प्रणा आयुगुं शतारुषत् दध्नेन स्नपयामि वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमो गलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमदनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः कपीश्वराय नमः दधिस्नानान् समर्क्रमसीति आज्यं शुक्रमसि ज्योतिरसि तेजोसि देवो वस्तवितोत्पुनात्वक्षेत्रेण पवित्रेण मसो सूर्यस्य रश्मिभिः आद्येन स्नपयामि अघोरेभ्यो तघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते रुद्ररूपेभ्यः आद्यस्नानान् समर्पयामि ते मधुक्षरन्ति सिन्धवः माद्वीर्णसन्पोषतिः मधुनक्तमधोषसि मधुमत्पार्थिवगुम्रजः मधुधियौरस्तु नः मधुमान्नो वनस्पतिर्मधुमागुम् अस्तु सूर्यः माद्वीर्गावो भुवन्तु नः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रप्रचोदयात् इति मधुपवस्व इति शर्करः स्वादुपवस्व दिव्याय जन्मने स्वाधुरिन्द्राय सुहवेतु नाम्ने स्वाधुर्मित्राय वरुणाय वायवे बृहस्पतये मधुमागमदाभ्यः शर्करया स्नपयामि ईशा सर्वविद्यानाम् ईश्वर सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो पंचमुखाञ्जनेय स्वामिने नमः इति शर्करस्नानान् समर्पयामि नीर्या अपला पुष्पायाश्च पुष्पिणीः बृहस्पतिप्रसूतास्तानो मुञ्चन्त्वगुंहसः कपीश्वराय नमः फलोदकं समर्पयामि।